पुरतः शूरे तिष्ठतो पार्श्वयो शिवा शङ्करो तिष्ठेन सर्वतो वायुस्तिष्ठतो ततोपरि सर्वतो ज्वालामाला परिवृतस्तिष्ठतो सर्वेष्वङ्गेषु सर्वा देवता यथा स्थानं तिष्ठन्तो मां रक्षन्तो सर्वमहाजनानां रक्षन्तो अग्निर्वाचस्थिरः वाचते हृदयं मयि अहमृते अमृतं ब्रह्मणि वायुर्मे प्राणे स्थिरः प्राणो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि स्थिरः चक्षुर्हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि स्थिरः मनो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि दिशो मे श्रोत्रे स्थिरः हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि आपो मे वेदसि स्थिरः क्षेत्रो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पृथिवी मे शरीरे स्थिरः शरीरं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि ओषधिमहयोतनो स्थिरः लोमानि हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पञ्चो मे हरे स्थिरः फलं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्ध्नि स्थितः मूर्धा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि ईशानो मे मन्यो स्थितः मन्यो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि आत्मा आत्मनि स्थितः आत्मा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पुनर्महात्मा पुनरायुरागात् पुनः प्राणः पुनरापूर्णमागात् वैश्वानरो रश्मिभिर्मामुधानः अन्तस्तिष्ठत्वमृतस्य गोपाः आत्मा वहन्तो हरयः सचेतश्चेदैरश्वैः माताचितैर्बलवद्भिर्मनोजवैराजाय शीघ्रं मम हव्याय शर्वो त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् गौरी विमाय सलिलानि रक्षन्ते गवरे निषदे सा चतुष्पदी अष्टापदी नवपदी बभूभुजे सहस्राक्षरा परमे व्योमन् नमस्ते रुद्रमण्यव उदो दैशवे नमः नमस्ते अश्वतन्वने वासुभ्यामुदते नमः ह्रीं नमः शिवाय सत्योपादं प्रपद्यामि सत्योजाताय मयि नमो नमः भवे भवेनाति भवे भवस्वमान् भवोद्भवाय नमः ॐ येषु कुम्भेषु कलशेषु अस्यां प्रतिमायां ऋत्विकाधिन्याख्य महाप्रायश्चित महाशिव आराधने कर्मणि आदित्यात्मक रुद्रमावाहयामि स्थापयामि पूजयामि अस्मिन् कम्बे शिवं ध्यायामि अस्मिन् कलशे शिवं ध्यायामि अस्मिन् कलशे रुद्रमावाहयामि अस्मिन् कलशे शङ्करं ध्यायामि अस्मिन् कलशे नीललोहितं ध्यायामि अस्मिन् कलशे ईशानं ध्यायामि अस्मिन् कलशे वीर्यं ध्यायामि अस्मिन् कलशे भीमं ध्यायामि अस्मिन् कलशे देवदेवं ध्यायामि अस्मिन् कलशे भवोद्भवं ध्यायामि अस्मिन् कलशे आदित्यात्मक श्री रुद्र मङ्गलद्रं रुद्रं ध्यायामि आवाहयामि स्थापयामि पूजयामि महादेव शिवो रुद्रशङ्करो नीललोहितः ईशानो विजयो भीमो देवदेवोद्भवोद्भवः आदित्यात्मश्री रुद्रैश्चैव रुद्रा एकादशस्वराः ॐ भूर्भुवस्सुवरो येषु कुम्भेषु सकल
तीर्थाधिपतिम् आदित्यात्मकरुद्रं वरुणं समेत आदित्यात्मकरुद्रमावाहयामि स्थापयामि पूजयामि ॐ स्यातयुषु शिवतमा शिवं भगवते नमः शिवाय पतयानो रुद्रमृडय ॐ ह्रीं नमः शिवाय शिवायै रक्तसिंहासनं समर्पयामि या ते रुद्रशिवातनोरघोरपापकाशिनी दयानस्तनुवाचन्दमया गिरिशन्दाभिजागशी ॐ ह्रीं नमः शिवाय शिवायै भवे भवेनादिर्भवे भवे भवस्वमान् आदित्यात्मकरुद्राय नमः पादयोः पाद्यं समर्पयामि यामिशङ्गिरिशं सहस्रे विवर्षस्तवे शिवां गिरिप्रदां गुरुमाहितं से पुरुषं जगते ओम नमः शिवाय ओम श्री आवाहितस्ते इष्टदेवता श्री आदित्यात्मकरुद्राय नमः दत्तसिंहासनादि समस्तोपचारान् समर्पयामि अस्य श्री आदित्यात्मकरुद्र महाकलशस्थापनाख्यं कर्म करिष्ये आदित्यात्मकरुद्र महाशिवदेवता प्राणप्रतिष्ठापन महामन्त्रस्य ब्रह्मा विष्णु महेश्वरार्चयः रुद्रशान्ति प्राणशक्ति प्रादेवता राम बीजं ह्रीं शक्तिः रों कीलकम् आवाहित आदित्यात्मकरुद्र श्री रुद्रदेवता प्राणप्रतिष्ठापसिद्ध्यर्थे जपे विनियोगः रामंगुष्टाभ्यां नमः भीमसेभ्यां नमः रोमध्यमाभ्यां नमः प्रेमनादिकाभ्यां नमः रोमकृष्णाभ्यां नमः रः करतलकरपुष्टाभ्यां नमः रामहृदयाभ्यां नमः